श्रीगणेशाय नमः अथ श्रीगणपति अथर्वशीर्षम् हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यम् ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवतारम् अवधातारम् अवानुचाणम् अवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयस् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः अवस्थात्रयातीतः त्वं देहत्रयातितः अवस्थात्रयाती त्वं कालत्रयातितः त्वं मूलाधारस्थितोऽसि नित्यं त्वं, त्वं शक्तित्रयात्मकः त्वाम योगिनो ध्यायन्ति नित्यम् त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरो गणादिपूर्वमुच्चार्य वर्णादिस्तदनन्तरम् अनुस्वारपरतरः अर्धेन्दुलसितं तारेण वृद्धम् एतत्तव मनुस्वरूपं गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादस्सन्धानं संहिता सैषा गणेशविद्या गणकऋषिः निजृद्गायत्री छन्दः गणपतिर्देवता ॐ गङ्गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुरहस्तं पाशमङ्कुशधारिणं रदञ्च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः रक्तपुष्पैः सुपूजितम् भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतञ्च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदरायैकदन्ताय विघ्ननाशिने शिवसूताय श्रीवरदमूर्तये नमः एतदथर्वश्रयोधीते स ब्रह्मभूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वतः सुखमेधते स पञ्चमहापात् प्रमुच्यते सायमधीयाणो दिवसकृतं पापं नाशयति प्रातरधियाणो रात्रिकृतं पापं नाशयति सायं प्रातः अपापो भवति अपापो भवति धर्ममर्थं कामं मोक्षं च विन्दति इदमथर्व देवं यो यदि मोहाद्दास्यति स पापियान् भवति सहस्रावर्तनात् यं यं काममधीते तं तम तम् अनेन साधयेत् चतुर्थामश्णं जपति स विद्यावान् भवति अनेन गणपति मबिषिञ्चति स विद्यावान् भवति इति अथर्वणवाक्यं ब्रह्माद्यावरणं विद्यात् न बिभेति कदाचणेति यो दुर्वाङ्कुरैर्यजति स वैश्रवणोपमोपभवति यो दुर्वाङ्कुरैर्यजति स वैश्रवणोपमो भवति यो लाजैर्यजति स यशोवान् भवति स भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यस्साज्यं समिद्भिर्यजति स सर्वं लभते स सर्वं लभते अष्टो ब्राह्मणान् इत्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमा सन्निधो वा जपत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते स भवति स भवति य एवं वेद इत्युपनिषत् ॐ भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमा रक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्ट्वांस्तनुभिः व्यषेमदेवहितं यदायुः ॐ स्वस्तिनो इन्द्रो रुद्रश्रवाः स्वस्तिनः पूषा विश्वदेवाः स्वस्ति नस्तारक्षो अरिष्टनेमिस्वस्तिनो बृहस्पतिर्दधातु ॐ सहणावतु सहणो भुनक्तु सह वीर्यङ्कर्वावहै तेजस्विनावधीतमस्तु